गन्धलिपितयोगर्भस्त्रपुष्पयोरस्। ଦୀର୍ଘାୟ ସ୍ୱାୟ ବଲାୟ ବର୍ଚ୍ଚସ। माधव माधव विष्णु माधव माधव हरि स्मरन्ति साधव नित्य सर्वकार्येषु माधव। सावित्रे सत्यभामा हिमगिरितनया रुन्धति जम्बुकन्या लोपामुद्रा सुभद्रा रतिधृति कमला रेवती रुक्मणी च रम्भा मेना जसुदा सुरपुरवनिता जानकी बाणपुत्री सर्वे सौभाग्यदाता सकलगुणजुता। फलिपितयो गर्भस्त्र पुष्पयोरस्त्र मन्त्रणान्ये निघरसुवादों विष्णुः सधय्य सन्दोः दुमिन्द्रिया तस्मै सन्तो अपवित्रो पवित्रो वा सर्ववस्थाङ्गारयतुं आसन शुद्धिमन्त्रस्य अहमेरुकृष्टऋषि तुळि छन्द श्रीकुर्म देवता अनन्त बीजं पृथिवी सगति मम आसने विनियोग हवं पृथिवी स्वाहा हृदय परमात्मानं नमः पृष्ठक्षेत्रपालाय नमः। ॐ विचिन्तयति एकदेव समाधित यन्त्रमन्त्री समाहित गन्धलिपितयोगर्भस्त्र पुष्पयोरस्त्रं नमः गुरुमाय नमः नमः। सावित्री दिव्यै सपदे पादासनं नमः। सावित्री दिव्यै सपदे वर्घ्य स्वाहा। सावित्री दिव्यै मय देवी परिपूर्ण तदस्मे आया हि सावित्री देवी। ओम सावित्री त्वं वेदमाता ब्रह्मा देहार्धधारिणे भूवर भुवस्व सावित्री दिव्यै तव चरणारविन्दयुगले अर्घ्यं समर्पयामि समर्पयामि। ओम सावित्री त्वं वेदमाता सावित्री दिव्यै। सावित्री दिव्यै एषः। त्वं वेदमाता ब्रह्मा देहार्धधारिणे सावित्री दिव्यै अर्घ्यं समर्पयामि समर्पयामि। ओम आजीवितं वर्चसंयुक्तं ब्रह्मणां योजित निभं तमोलोकाय देवानां दीपोऽयं प्रतियुध्यतां अतर पितरो मादयध्वं यथा भागमा यथा योधं अमिमदं तपितरो यथा भागमा यथा योषम्। ओम चन्दनस्य महापुण्य हरते नित्य लक्ष्मी वसति सर्वदा गन्धद्वारां धराधर सान्निध्य पुष्पं परिशोणि। सुचक्षाह मखिभ्यागो सुवरचा मुखेन सुसुपर्णाभ्यां भयासः। ओम चन्दनस्य महापुण्य पवित्र पापनाशन आपदहरते नित्यं लक्ष्मी वसति सर्वदा। रविचन्द्र मङ्गलं च बुधं च गुरुणे तथा शुक्र शनि राहुकेतु सर्वे नवग्रह एकादशस्था फलदा भवतु। नारायण महाप्रभु सुप्रसन्न वरदोमस्तु सुदृष्टिରେ ଚାହିଁଥାନ୍ତୁ ଦୀର୍ଘାୟୁ ଭବନ୍ତୁ ହେ ପ୍ରଭୁ। ଧନ ଜନ ଗୋପଲକ୍ଷ୍ମୀ ପରିପୂର୍ଣ୍ଣ ଛିଦ୍ରମସ୍ତୁ ଆଶିଷ ସନ୍ତୁ ପ୍ରଭୁ। ସବୁ ଓଳିଯିବ। ନାରାୟଣ ମହାପ୍ରଭୁ ସୁପ୍ରସନ୍ନ ବରଦମସ୍ତୁ ସୁଦୃଷ୍ଟିରେ ଚାହିଁଥାନ୍ତୁ ସାବିତ୍ରୀ ଦିବ୍ୟଇ ସୁଦୃଷ୍ଟମା କରନ୍ତୁ। ମୁଁ ଚାନ୍ଦକୁ କହିଲି।